देवारागवक्त्रां वरमणिमकुटां विद्रुमश्रोत्रभूषाम् हाराग्रैवेयतुङ्गस्तनभरनमितां पीतकौशेयवस्त्राम् देवीं दक्षोर्ध्वहस्ते मुसलमथ परं लाङ्गलं वा कपालम् वामाभ्यां धारयन्तीं कुवलयकलितां श्यामलां सुप्रसन्ना। ऐं ग्लौं ऐं नमो भगवति वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धे।